ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः शुभलक्ष्मी नमस्तुभ्यं शुभप्रदगृहेश्वरी शुभं देहि धनं देहि शोभनं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं शुभलक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः शुभलक्ष्मी नमस्तुभ्यं शुभप्रदगृहेश्वरी शुभं देहि धनं देहि शोभनं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं शुभलक्ष्म्यै नमः।